श्रीमद्भागवते महापुराणे तृतीयस्कन्धे अथ त्रयोदशोऽध्यायः। श्रीशुक उवाच निशम्य वाचं वदतो मुनेः पुण्यतमां नृप भूयः पप्रच्छ कौरव्यो वासुदेव कथाधृतः। विदुर उवाच स वै स्वायम्भुवः सम्राट् प्रियः पुत्रः स्वयम्भुवः प्रतिलभ्य प्रियां पत्नीं किं चकार ततो मुने। चरितं तस्य राजर्षेः आदिराजस्य सत्तम ब्रूहि मे श्रद्धदानाय विश्वक्सेनाश्रयो ह्यसौ। श्रुतस्य पुंसां सुचिरश्रमस्य नन्वञ्जसा सूरिभिरीडितोऽर्थः तत्तद्गुणानुश्रवणं मुकुन्द पादारविन्दं हृदयेषु येषाम्। श्रीशुक उवाच इति ब्रुवाणं विदुरं विनीतं सहस्रशीर्ष्णश्चरणोपदानं प्रहृष्ट रोमा भगवत्कथायां प्रणीयमानो मुनिरभ्यचष्ट। मैत्रेय उवाच यदा स्वभार्यया साघं जातः स्वायम्भुवो मनुः प्राञ्जलिः प्रणतश्चेदं वेदगर्भमभाषत। त्वमेकः सर्वभूतानां जन्मकृत् वृद्धितः पिता तथापि नः प्रजानां ते शुश्रूषा केन वा भवेत्। तद्विदेहि नमस्तुभ्यं कर्मस्वीड्यात्मशक्तिषु यत्कृत्वेह यशो विश्वक अमुद्र च भवेद् गतिः। ब्रह्मोवाच प्रीतस्तुभ्यमहं तात स्वस्तिस्ताद्वां क्षितीश्वर यन्निर्व्यलीकेन हृदा शादिमेत्यात्मनार्पितम्। एतावत्यात्मजैर्वीर कार्याह्यपचितिर्गुरौ शक्त्या प्रमत्तैर्गृह्येत सादरं गदमत्सरैः। सत्त्वमस्यामपत्यानि सदृशान्यात्मनो गुणैः उत्पाद्य शासधर्मेण गाम्यज्ञैः पुरुषं यज। परं शुश्रूषणं मह्यं स्यात् प्राजरक्षया नृप भगवांस्ते प्रजाभर्तुः हृषीकेशोऽनुतुष्यति। येषां न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां श्रमो ह्यपार्थाय यदात्मानादृतः स्वयम्। मनुरुवाच आदेशेऽहं भगवतो वर्तेय अमीव सूदन स्थानं द्विहानुजानीहि प्रजानां मम च प्रभो। यदोगः सर्वसत्त्वानां महीमग्ना महाम्बसि अस्या उद्धरणे यत्नो देवदेव्या विधीयताम्। मैत्रेय उवाच परमेष्टि त्वपां मध्ये तथा सन्नामवेक्ष्य गां कथमेनां समुन्नेष्य इति दध्यौ दियाचिरम्। सृजतो मे क्षितिर्वार्भिः प्लाव्यमाना रसां गता अतात्र किमनुश्चेयम् अस्माभिः सर्गयोजितैः यस्याहं हृदयादासं स ईशो विददातु मे। इत्यभिध्यायतो नासा विवरात् सहसा नग वराहतो को निरगाद् अङ्गुश्च परिमानकः। तस्याभिपश्यतः कस्तः क्षणेन किल भारत गजमात्रः प्रववृदे तदद्भुतमभून्महत्। मरीचिप्रमुखैर्विप्रैः कुमारैर्मनुना सह दृष्ट्वा तत्सौकरं रूपं तर्कयामास चित्रदा। किमेतत् सौकरव्याजं सत्त्वं दिव्यमवस्थितम् अहो बताश्चर्यमिदं नासायामे विनिसृतम्। दृष्टोऽङ्गुश्च शिरो मात्रः क्षणात् गण्डशिला समः अभिस्विद् भगवानेश यज्ञो मे खेदयन्मनः। इति मीमांसतस्तस्य ब्रह्मणः सह सूनुभिः भगवान् यज्ञपुरुषो जगर्जागेन्द्रसन्निभः। ब्रह्मानं हर्षयामास हरिस्तांश्च द्विजोत्तमान् स्वगर्जितेन कगुभः प्रतिस्वनयथा विभुः। निशम्यते गर्गरितं स्वकेद क्षयिष्णुमायामय सूकरस्य जनस्तपः सत्यनिवासिनस्ते त्रिभिः पवित्रैर्मुनयो गृह्णन् स्म। तेषां सतां वेद विधानमूर्तिः ब्रह्मावदार्यात्मगुणानुवादं विनद्य भूयो विबुधोदयाय गजेन्द्रलीलो जलमाविवेश। उत्क्षिप्तवालः कचरः कठोरः सटा विदुन्वन् कररोमशत्वक् कुराहताभ्रसितदंश्र ईक्षा ज्योतिर्बभासे भगवान् महीद्रः। ग्रानेन पृथ्व्याः पदवीं विजिग्रन् क्रोडापदेश स्वयमध्वराङ्गः करालदंश्रोप्य करालदृग्भ्याम् उद्वीक्ष्य विभ्रान् गृणतो विशत्कम्।
सवज्रकूटाङ्गनिपातवेग विशीर्णकुक्षिस्तनयन्नुदन्वान् उत्सृष्ट दीर्घोर्मिभुजैरिवार्तः शुक्रोशयज्ञेश्वर पाहि मेति कुरैक्षुरप्रैर्दरयंस्तदाप उत्पारपारं त्रिपरूरसायां ददर्शगां तत्र सुषुप्सुरघ्रे यां जीवदानीं स्वयमभ्यदत्त स्वदं श्रयो धृत्य महीं निमग्नां सवुत्थितः संरुरुचेरसायाः तत्रापि दैत्यं गतया पतन्तं सुनाभसन्दीपित तीव्रमन्युः जगानरुन्धानमसह्य विक्रमं सलीलयेभं मृगराडिवाम्बसि तत्रक्तपङ्काङ्कितगण्डतुण्डो यथा गजेन्द्रो जगतीं विबिन्दन् तमालनीलं सितदन्तकोट्या क्ष्मामुत्क्षिपन्तं गजलीलयाङ्ग प्रज्ञाय बद्धाञ्जलयोऽनुवाकैः विरिञ्चि मुख्या उपतस्तुरीशम् ऋषय ऊचुः जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यत्रोमगर्तेषु निलिल्युरध्वराः तस्मै नमः कारणसूकराय ते रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदत्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोमसु आज्यं दृशित्वङ् चादुर्होत्रम् सृक्तुण्ड आसीत् स्रुव ईशनाशयोः इडोदरे चमसाः कर्णरन्तरे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपसदः शिरोदरं त्वं प्रायणीयोदयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सत्यावसत्यं चितयोऽसवोहिते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवदातवः सत्राणि सर्वाणि शरीरसन्धिः त्वं सर्वयज्ञक्रतुरिश्चिबन्धनः नमो नमस्ते किल मन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्य भक्त्यात्मजयानुभावित ज्ञानाय विद्या गुरवे नमो नमः दंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधर भूसभूधरा यतावनान्नी सरतो दता धृता मदङ्गजेन्द्रस्य सपत्र पद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दताधृतेन ते चकास्ति शृङ्गोडगणेन भूयसा कुलाचलेन्द्रस्य यतैव विभ्रमः संस्थापयैनां जगतां सतुस्तुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निम् इवारणावदाः कश्रद्दधीतान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणम् न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयम् विदुन्वता वेदमयं निजं वपुः जनस्तपः सत्यनिवासिनो वयम् शटाशिकोद्धूत शिवाम्बुबिन्दुभिः विमृज्यमाना वृषमीश पाविताः स वै बत भ्रश्च मतिस्तवैषदे यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विदेहिशम् मैत्रेय उवाच इति उपस्थीयमानस्तैः मुनिभिर्ब्रह्मवादिभिः सलिले स्वकुराक्रान्त उपादत्तावितावनिम् स इत्थं भगवानूर्वीं विश्वक्सेनः प्रजापतिः रसाया लीलयोन्नीताम् अप्सुन्यस्य ययौ हरिः य एवमेतां हरिमेधसो हरेः कथां सुभद्रां कथनीयमायिनः शृण्वीत भक्त्या श्रव एतवोषतीं जनार्दनोऽस्य सुहृदि प्रसीदति तस्मिन् प्रसन्ने सकलाशिषां प्रभौ किं दुर्लभं ताभिरलं लवात्मभिः अनन्यदृष्ट्या भजतां गुहाशयः स्वयं विदत्ते स्वगतिं परः पराम् को नाम लोके पुरुषार्थसारवित् पुरा कथानां भगवत्कथासुधाम् आपीय कर्णाञ्जलिभिर्भवापहाम् अहो विरज्येत विना नरेतरम् इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे वराह प्रादुर्भावानुवर्णने 13 त्रयोदशोऽध्यायः।